भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् गुरुसाक्षात्परब्रह्मा तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः Om shri mrim saraswatyai namaha hari om tatsat shri guru bhyo namaha hari om everyone and welcome to another session of gita yoga today let us learn the last 3 shlokas of the second chapter 70 71 72 also followed by the ending shloka णम् आपूर्यमाणम् अचल अचल प्रतिष्ठं प्रतिष्ठं समुद्रं समुद्रम् आपः आपः प्रविशन्ति प्रविशन्ति यद्वत् यद्वत् तद्वत् तद्वत् तद्वत, कामाः कामाहा कामाहा यम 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 प्रविशंती प्रविशंती सर्वे सह न काम काम कामी कामी आपूर्यमाणमचल प्रतिष्ठम् आपूर्यमाणमचल समुद्रमापः प्रविशन्ति यद्वत् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे तद्वत् कामा प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी सशान्तिमाप्नोति न कामकामी आपूर्यमाणमचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् आपूर्यमाणमचलप्रतिष्ठम् समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी तद्वत् कामायं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी प्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी आपूर्यमाणमचल समुद्रपति यद न कामकामी। जस्ट एज रिमेन्स अंडिस्टर्ब बाय द इनसेसेंट फ्लो ऑफ वाटर्स फ्रॉम रिवर्स मर्जिंग इनटू इट, इट द सेज़ दु इज अन्ड ನದಿಗಳಿಂದ ಹರಿಯುವ ನೀರಿನ ನಿರಂತರ ಹರಿವಿನಿಂದ ಸಾಗರವು ಹೇಗೆ ವಿಚಲಿತಗೊಳ್ಳುವುದಿಲ್ಲವೋ ಹಾಗೆಯೇ ತನ್ನ ಸುತ್ತಲೂ ಇರುವ ವಸ್ತುಗಳ ಹರಿವಿನಿಂದ ಕದಲದ ಋಷಿಯು ಶಾಂತಿಯನ್ನು ಪಡೆಯುತ್ತಾನೆ ಆದರೆ ವಸ್ತುಗಳಿಂದ ಆಸೆಗಳನ್ನು ಪೂರೈಸಲು ಶ್ರಮಿಸುವ ವ್ಯಕ್ತಿಯು ಅಲ್ಲ ವಿಹಾಯ ವಿಹಾಯ ಕಾಮಾನ್ ಕಾಮಾನ್ ಯಹ. सर्वान सर्वान पुमान पुमान चरति चरति निस्प्रुहा हा निस्प्रुहा हा निरमामा हा निरमामा हा निराहंकारा हा सह सह शांतिम शांतिम अधिगच्छति अधिगच्छति विहाय कामान्य सर्वान् विहाय कामान्य सर्वान् उमांश्चरति निस्पृहः उमांश्चरति निस्पृहः निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति सशान्तिमधिगच्छति विहाय कामान्य कामान्यसर्वान् पुमांश्चरति निस्पृहः विहाय कामान्य कामान्यसर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति निर्ममो निरहङ्कारः सशान्तिमधिगच्छति विहाय कामान्य सर्वान् उमांश्चरति निःस्पृहः निरहङ्कारः स शान्तिमधिगच्छति विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति देट् पर्सन् ಎಲ್ಲ ಭೌತಿಕ ಆಸೆಗಳನ್ನು ತ್ಯಜಿಸಿ ದುರಾಶೆ ಮಾಲೀಕತ್ವ ಮತ್ತು ಅಹಂಕಾರದಿಂದ ಮುಕ್ತನಾಗಿ ಅಂದರೆ ನಾನೂ ನನ್ನದು ಎಂಬ ಭಾವನೆಯನ್ನು ತ್ಯಜಿಸಿರುವವ ಈ ರೀತಿಯಲ್ಲಿ ಬದುಕುವ ವ್ಯಕ್ತಿಯು ಪರಿಪೂರ್ಣ ಶಾಂತಿಯನ್ನು ಪಡೆಯುತ್ತಾನೆಷಾ ಏಷ ಬ್ರಾಹ್ಮಿ ಬ್ರಾಹ್ಮಿ ಸ್ಥಿತಿ ಸ್ಥಿತಿ पार्थ पार्थ न न ए नाम ए नाम प्राप्य प्राप्य विमुह्यति विमुह्यति स्थित्वा स्थित्वा अस्याम अस्याम अंत अंत काले काले अपि अपि

नैनाम् प्राप्य विमुह्यति स्थित्वा अन्त स्थित्वास्याम् अन्तकालेऽपि ब्रह्म निर्वाणम् ऋच्छति ब्रह्म

ति स्थित्वास्याम् अन्तकालेऽपि ब्रह्म निर्वाणति एषा ब्राह्मी स्थितिः पार्थ नैनाम् प्राप्य विमुह्यति स्थित्वास्यामन्तकालेऽपि ब्रह्म निर्वाण मृति ब्राह्मी स्थित पार्थ नैना प्राप्य विमुह्य स्थित ब्रह्म निर्वाण मृति ओ पार्थ सच इज द स्टेट ऑफ एन एनलाइटेड सोल ಯವಾದ ಆತ್ಮದ ಸ್ಥಿತಿ ಏನೆಂದರೆ ಅದನ್ನು ಸಾಧಿಸಿದವನು ಮತ್ತೆ ಎಂದಿಗೂ ಭ್ರಮೆಗೆ ಒಳಗಾಗುವುದಿಲ್ಲ ಸಾವಿನ ಸಮಯದಲ್ಲಿಯೂ ಈ ಪ್ರಜ್ಞೆಯಲ್ಲಿ ಸ್ಥಾಪಿತನಾಗಿ ಅವನು ಜೀವನ ಮತ್ತು ಮರಣದ ಚಕ್ರದಿಂದ ಬಿಡುಗಡೆ ಹೊಂದುತ್ತಾನೆ ಮತ್ತು ಪರಮಾತ್ಮನ ನಿವಾಸವನ್ನು ತಲುಪುತ್ತಾನೆ ಓಂ सत् सत् इति इति श्रीमत् श्रीमत् भगवत् भगवत् गीतासु गीतासु उप उप नि नि षड् षड् सु ब्रह्म ब्रह्म विद्यायां विद्यायाम् योग योग शास्त्रे शास्त्रे श्री कृष्ण श्री कृष्ण अर्जुन अर्जुन संवादे संवादे सांख्य सांख्य, सांख्य योगो योगो नाम नाम द्वितीयो द्वितीयो अध्यायः तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे ्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ओ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् Yoga Shastre Shri Krishna Arjuna Samvade Sankhya Yoga Nama Dviti Dhyaya. Om Truth is. Thus ends the second chapter of the Bhagavad Gita Upanishad entitled The Yoga of Right Perception which contains the Brahma Vidya Yoga Shastras in the form of a dialogue between Shri Krishna and Arjuna. Here, Brahma Vidya means knowledge of oneness of Jiva, Jagat and Ishwara. Yogashastra refers to knowledge of techniques for erasing the duality of self and world. Upanishad refers to sitting down near a self-realized guru ಆರ್ ಆರ್ ಕಲ್ಮಿನೇಷನ್ ಆಫ್ ಆಫ್ ವೇದಾಸ್ ಓಂ ಸತ್ಯವೇ ಹೀಗೆ ಬ್ರಹ್ಮವಿದ್ಯೆ ಯೋಗಶಾಸ್ತ್ರಗಳನ್ನು ಉಳ್ಳ ಶ್ರೀಕೃಷ್ಣ ಮತ್ತು ಅರ್ಜುನನ ನಡುವಿನ ಸಂಭಾಷಣೆಯ ರೂಪದಲ್ಲಿ ಇರುವ ಸರಿಯಾದ ಗ್ರಹಿಕೆ ಎಂಬ ಶೀರ್ಷಿಕೆಯ ಭಗವದ್ಗೀತೆ ಉಪನಿಷತ್ನಲ್ಲಿ ಎರಡನೇ ಅಧ್ಯಾಯವು ಮುಗಿಯುತ್ತದೆ ಇಲ್ಲಿ ಬ್ರಹ್ಮವಿದ್ಯೆ ಎಂದರೆ ಜೀವ ಜಗತ್ತು ಮತ್ತು ಈಶ್ವರ ಏಕತ್ವದ ಜ್ಞಾನ ಅದ್ವೈತ ಜ್ಞಾನ ಯೋಗಶಾಸ್ತ್ರ ಎಂದರೆ ನಾನು ಮತ್ತು ಪ್ರಪಂಚ ಎಂಬ ದ್ವಂದ್ವವನ್ನು ಅಳಿಸುವ ತಂತ್ರದ ಜ್ಞಾನ ಉಪನಿಷದ್ ಎಂದರೆ ಸತ್ಯದ ಸಾಕ್ಷಾತ್ಕಾರ ಪಡೆದ ಗುರುವಿನ ಬಳಿ ಕುಳಿತು ಅರಿಯುವುದು ಅಥವಾ ಎಲ್ಲ ತಿಳುವಳಿಕೆಯ ಪರಾಕಾಷ್ಠೆ ಎಂದು ಅಥವಾ ವೇದಗಳ ಅಂತಿಮ ಭಾಗ ಹೀಗೆ ನಾವು ಭಗವದ್ಗೀತೆಯ ಎರಡನೇ ಅಧ್ಯಾಯವನ್ನು ಮುಗಿಸೋಣ ಹರಿಹೋಂ ಶ್ರೀಕೃಷ್ಣ असतोमा सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं तत्सत् श्रीगुरुभ्यो नमः सर्वं श्रीकृष्णार्पणमस्तु थैंक यू फॉर थैंक टुडे धन्यवाद विजय जी प्रेम जी धन्यवाद